गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः. सो व्यैख्यतिथि शब्दस्य अर्थः उक्तः. व्यैख्यतिथि इख धातोः दिवादिगणरूपं वैदिकत्वात्. यद्यपि इख गतौ इख गतौ धातुः इति केनचिदुक्तम्. इख गतौ केनचित् कैलासाश्रमस्वामिना उक्तम्. इख गतौ इति यद्यपि भ्वादिगणं प्रथमगणधातुः तथापि बरीता ಇಲ್ಲ ಪೆನ್ನು. जस्ट अ मिनट. तथापि तस्य षण्णन्तत्वेन वैदिकत्वात् षण् व्याकरणं. षण् इत्युक्ते दिवादिगणं. त्वेन कृते चति वि उपसर्गपूर्वक वि प्लस् इख किं भवति? व्यैख्यत् भवति. लङ् रूपम्. अहमत्र लिखामि यतोहि श्रीचरणैरपि व्यैख्यतिथि. व्यैख्यतिथि अस्य अर्थः द्वितीयार्थः एव युज्यते इति श्रीचरणैरपि उक्तम्. द्वितीयार्थः कः तदपि अत्र लिखामि. तेन अग्रे क्लेशो न भविष्यति. 13 पेज् नम्बर् कन्नडग्रन्थे अत्र लब्धम्. वावदिशत् अत्र ಅಂದರೆ ದ್ವಿತೀಯಾರ್ಥಂ ವ್ಯಕ್ತಂ ಜ್ಞಾತವಾನ್ ಉಕ್ತವಾಂಶ್ಚ ಅಲ್ಲವೇ? ಈ ಭಾಷ್ಯಕ್ಕೆ ಎರಡು ಅರ್ಥಗಳನ್ನು ವ್ಯಾಖ್ಯಾನದಲ್ಲಿ ಕೊಟ್ಟಿದೆ. ಎರಡನೆಯದೇ ಸರಿ ಎಂದು ತೋರುತ್ತದೆ. ವ್ಯಕ್ತಂ ಜ್ಞಾತವಾನ್ ಉಕ್ತವಾಂಶ್ಚ. लिखामि अत्र व्यक्तं ज्ञातवान् उक्तवांश्च. अस्तु अग्रे गच्छामः. सन् आदौ एतावत्पर्यन्तं सर्वं सृष्ट्वा एतत् सर्वं मंत्रं पठामि. एतत् सर्वं सृष्ट्वा जीवरूपेण प्रविष्ट स जातो भूतान्यभिव्यैख्यत्. स जीवरूपेण जातः. जीवरूपेण जातः इत्युक्ते जीवात् पूर्वमुक्तं जगद्रूपेण च. जगद्रूपेण आत्मानं सृष्ट्वा स्वयं च जीवरूपेण अत्र जातः इत्युक्ते प्रविष्टः इति. जातरूपेण प्रविश्य च भूतानि अभिव्यैख्यत्. अभिव्यैख्यत् इत्युक्ते ಭೂತಾನಿ ಅಭಿವ್ಯೈಖ್ಯತ್ ಹೊಂದುತ್ತಾನೆ ಇಲ್ಲಪ್ಪ. ಏನೇನೋ ಸ್ಟ್ರಗಲ್ ಮಾಡ್ತಾ ಇದ್ದಾರೆ, ಹೊಂದುತ್ತಾ ಇಲ್ಲ. ಸ್ವಾಮೀಜಿ ಏನು ಹೇಳಿದ್ದಾರೆ? ಭೂತಗಳನ್ನು ವಿಂಗಡಿಸಿ ಹೇಳಿದನು. ಓಹೋ, ಅಭಿವ್ಯೈಕ್ಯತಂದರೆ ಮುಂದಿನ ವಾಕ್ಯಕ್ಕೆ ಕನೆಕ್ಷನಾ? ಓ, ಅದನ್ನು ಅವಗತಂ. ಕರೆಕ್ಟ್. ಭೂತಾನಿ ಅಭಿವ್ಯೈಕ್ಯತ್. ಆ ಒಂದು ಕ್ರಿಯೆಯಲ್ಲಿ ಪೂರ್ವಕ್ಕೆ ಎರಡಕ್ಕೆ ಕರೆಕ್ಟ್. ಅಂದರೆ ಸ ಜಾತಃ ಭೂತಾನ್ಯಭಿವ್ಯೈಖ್ಯತ್. ಅಭಿವ್ಯೈಖ್ಯತ್ ಇತ್ಯುಕ್ತೆ ಭೂತಾನಿ ವ್ಯಾಕರೋತ್. ಭೂತಾನಿ ಪಂಚಭೂತಾನಿ ವ್ಯಾಕರೋತ್. न केवलं पंचभूतानि सर्वजीवानि च जीवांश्च. भाष्ये पश्यामि. स जातः शरीरे प्रविष्टः इति भाष्ये एव स्पष्टं भवति. एवं किल? भाष्यमेव पश्यामः. स जातः इत्युक्ते शरीरे प्रविष्टः जीवात्मना.
एतत्तु स्पष्टमेव अस्ति। अनन्तरं भूतानि अभिव्यैक्यत् इत्युक्ते भूतानि व्याकरोत्। भूतानि व्याकरोत् इत्युक्ते भाष्ये नास्ति भूतानि व्याकृत्य अवोचत् इति वक्तव्यं। भूतानि व्याकरोत् ಅವದಚ್ಚ ಹೊಂದುತ್ತಾ ಇಲ್ಲ. ಐ ಥಿಂಕ್ ಇನ್ಸ್ಟೆಡ್ ಆಫ್ ವೇಸ್ಟಿಂಗ್ ಟೈಮ್, ಐ ಥಿಂಕ್ ನಾನು ಅನಂತರ ಕಾಲೇ ನಾನು ನಿಧಾನವಾಗಿ ನಾನೇ ಸೆಟಲ್ ಮಾಡಿ ಹೇಳ್ತೀನಿ. ನಿಶ್ಚಿತ್ಯ ವಕ್ಷ್ಯಾಮಿ ಅಧುನಾತು ಅಗ್ರೆ ಗಚ್ಚಾಮಃ ಏವಂ ಅನಿಶ್ಚಿತಮೇವ ತ್ಯಕ್ತ್ವಾ ಅಗ್ರೆ ಗಚ್ಚಾಮಃ ಸಮಯಃ ವೃಥಾ ಭವಿಷ್ಯತಿ. ಅನ್ಯಚ್ಚ ಸ ಕಿಮಿಹ ಅನ್ಯಂ ವಾ ವದಿಷ್ಯತಿ ವಾಕ್ಯಮಪಿ ಭಾಷ್ಯಕಾರೇಣ ತ್ಯಕ್ತಂ. ಭಾಷ್ಯಕಾರೇಣ ಅನಂತರವಾಕ್ಯಮಪಿ ತ್ಯಕ್ತಂ. एतत् इतोपि निश्चयेन वक्तव्यं. भाष्यकारेण त्यक्तत्वात्. त्यक्तत्वात् मीन्स् न त्यक्तं, कुत्रचित् लेखकप्रमादात् आदिमकाले एव लेखकः इत्युक्ते यो व्याख्यानं किञ्चित् दृष्ट्वा लिखति, तस्य प्रतिकृतिं करोति, तत्रैव तस्य प्रमादात् किमुच्यते उत्सृष्टमिति भाति. अत एव तत् वाक्येन संयोजनं स्पष्टं न भवति. अनन्तरं श्रीचरणानां व्याख्यानं च पठित्वा श्रीचरणैः किमपि स्पष्टीकृतं भवेत्, तदनन्तरं कृत्वा दर्शयामि. अधुना तु एतावत्पर्यन्तं अहमेव सर्वमस्मि, मत्तो अन्यत् किमस्ति. स किमिह अन्यं वा वदिष्यत्. इह मत्तो किमन्यं, किमिह इति किम् अन्यम् इति योजनीयं. किं शब्दः अन्यशब्देन योजनीयः. अत एव किमन्यम्. इह मीन्स् अत्र सः वा वदिष्यत्. सः वा वदिष्यत् इत्युक्ते स अवोचत् अथवा स वक्षति इति. स स्वामीजी वक्षति इति वदिष्यति इति गृहीतं. वदिष्यति. स किमिह मत्तो अन्यं किमिह अस्ति. मत्तः अन्यं किं वदामि. किं वदानि इति एव युज्यते. मत्तः अन्यं किं वदानि. वदिष्यामि वा वदिष्यतु. वदानि इति युक्ततरं भाति. मत्तः अन्यस्य अभावात् किमन्यं वदामि. मत्तः अन्यम् अस्ति इति किमन्यं वदामि इति एवम् अन्यस्य अभावात्. अन्यन्नास्ति एतावत्पर्यं तु स्वयमेव. अनन्तरं भाष्यकारैरुच्यते स कदाचित् परमकारुणिकेन आचार्येण मत्तो अन्यन्नास्ति इति अनुभवः. अहम् एकः एवास्मि, मत्तो अन्यन्नास्ति इति अनुभवः. किन्तु अनुभवस्य ज्ञानं तु गुरुमुखादेव भवति. अनुभवः अस्ति, किन्तु अनुभवस्य ज्ञानम् उपदेशेनैव जायते. सुषुप्तौ ब्रह्माहम् इति अनुभवः अस्ति. सुषुप्त्यनुभवः सर्वेषाम् अस्ति. सुषुप्तौ ब्रह्मैव अस्ति. स्वयं सुषुप्तौ ब्रह्ममात्रम् अद्वितीयं कालरहितं देशरहितं कालरहितः द्वेषरहितः स्वतःसिद्धः अस्ति. स्वयम् अस्ति. किन्तु तदेव मम परमार्थं स्वरूपम् इति न जानाति. यद्यपि सुषुप्तौ आत्मानं ब्रह्मास्मीति जानाति, किन्तु तदतिरिक्तं जाग्रत्पुरुषोऽपि अस्मि. जाग्रत्पुरुषोऽपि अस्मि इत्युक्ते सुषुप्तिम् एव स्वरूपं. सुषुप्तिस्तु आत्मनः स्वरूपं. तर्हि सुषुप्तौ ब्रह्मरूपेण विद्यमानोऽपि आत्मानं ब्रह्मत्वेन कुतो न जानाति. अत्र पश्य, सुषुप्तौ ब्रह्मरूपेण अस्ति स्वयं.
అద్వితీయం సర్వసంసారధర్మరహితః స్వతఃసిద్ధః సచ్చిదానందస్వరూపः అస్తి తథాపి ఆత్మానం బ్రహ్మత్వేన కుతో న జానాతి. అనుభవే అస్తేవ. అస్తు సత్యం సత్యం పరమార్థ అనుభవः బ్రహ్మానుభవः సర్వేషాం అస్తి సుషుప్తౌ అస్తి తథాపి ఆత్మానం సుషుప్తిస్వరూపమేవ న పశ్యతి అన్య అవస్థాద్వయవంతమపి పశ్యతి. జీవः సామాన్యజీవः ఆత్మానం కథమవగచ్చతి అవస్థాత్రయరూపోహం ఇత్యేవ పశ్యతి ఖలు. అహం సుషుప్తౌ అపి అస్మి, జాగ్రతి అపి అస్మి, స్వప్నేపి అస్మి. అహమస్మి సత్యమేవ, కింటు అహం కథమస్మి? అవస్థాత్రయవాన్ అస్మి ఇత్యుక్తే అవస్థాత్రయవంతం అస్మి. అవస్థాత్రయవంతం జానాతి ఆత్మానం. అవస్థాత్రయవంతమిత్యుక్తే జాగ్రతి సత్యప్రపంచం, సత్యప్రపంచో అస్తి, సత్యపురుషో జీవో అస్మి. తత్ర స్వప్నేపి కంచిత్ కాలం కల్పిత ప్రపంచః కల్పిత జీవः అస్మి. సుషుప్తౌ తు జీవభావరహితోస్మి, ప్రపంచభావరహితోస్మి. యద్యపి ప్రపంచరహితः జీవభావరహితः అస్మి ఇతి జానాతి, అనుభవపూర్వకం జానాతి. అనుభవతి, జానాతీతి కథనాపేక్షయా అనుభవతి ఇతి వదామः. అనుభవతి తథా. ఆత్మానం జాగ్రత్త ప్రపంచరహితం, జీవభావరహితం, దేహాదిరహితం అనుభవతి. కింటు సుషుప్తిం అనుభవన్నపి అహం న కేవలం సుషుప్తిస్వరూపः కింటు జాగ్రత్తరూపోపి అస్మి. అహం జాగ్రత్తరూపోహం అస్మి, స్వప్నరూపోపి అస్మి, సుషుప్తిరూపోపి అస్మి. ఏవం రూపత్రయవాన్ అహమస్మి. మమ స్వరూపం కిమిత్యుక్తే కదాచిత్ జీవభావరహితః, కదాచిదిత్యుక్తే సుషుప్తౌ జగజ్జీవభావరహితः తథాపి పునరాగచ్చామి, పునః జీవో భవామి, పునః జాగ్రత్త ప్రపంచో వర్తతే ఇతి. యదా జాగ్రత్త ప్రపంచः జీవభావः సత్యः వర్తతే, జాగ్రత్త ప్రపంచः జీవభావः జాగ్రతి సత్యः వర్తతే, కింటు అతః జాగ్రత్త పురుషः అహం కంచిత్ కాలం సుషుప్తిం గచ్చామి ఇతి మన్యతే. కంచిత్ కాలం స్వప్నం గచ్చామి, స్వప్నరూపం ఆత్మానం అనుభూయ పునః సుషుప్తిం గచ్చామి, తత్ర కంచిత్ కాలం సుషుప్తిం అనుభూయ పునరపి జాగరితం పునరాగచ్చామి. ఏవం ఆత్మానం అవస్థాత్రయేషు సంచరంతం పశ్యతి. అవస్థాత్రయేషు సంచరంతం అనేన అవస్థాత్రయేషు సంచరతి చేత్ తర్హి మమ స్వరూపం కిం? అవస్థాత్రయేషు పర్యాయేణ సంచరాణి పర్యాయేణ వర్తమానః ఇది పూర్వముక్తం. అంటే త్రిషు ఆవసతేషు తిసృషు ఆవసతేషు పర్యాయేణ వర్తమానః ఆత్మభావేన ఇది. ఏవం మన్యతే అహం తిసృషు అపి అవస్థాసు పర్యాయేణ వర్తమానోస్మి. అత ఏవ అంతతో గత్వా మమ స్వరూపం కిం ఇత్యుక్తే త్రయాణం సమ్మిళిత రూపమేవ సంయుక్త రూపం మమ. తిసృణాం అవస్థానాం సంయుక్త రూపం యదస్తి తదేవ మమ రూపం ఇతి మన్యతే. అహం తు వస్తుతః జాగరిత పురుషః, జాగరితి ప్రపంచయుక్తోహం జీవోహమస్మి. కదాచిత్ సయేవ జీవః స్వప్నే కంచిత్ కాలం కల్పిత జగత్ కల్పిత జీవభావం అనుభూయ కంచిత్ కాలం చ సుషుప్తౌ విశ్రమ్య పునః జాగరితం ఆగచ్చామి, జాగరితమేవ మమ మూలస్వరూపం ఇతి మన్యతే. జాగరితవస్థాయాం యథా విద్యతే, జాగరితవస్థాయాం యథా అస్మి తదేవ మమ ముఖ్యరూపం, తదేవ మమ ముఖ్యరూపం. తాదృశ ముఖ్యరూపః జాగ్రదవస్థాయాం వర్తమాన జీవः కంచిత్ కాలం జాగ్రత్త ప్రపంచం విస్మృత్య నతు సర్వతా అపనీయ
लौकिकाः एवं मन्यन्ते, मूलाविद्यावादिनोऽपि प्रक्रियाम् एवमेव रचयन्ति। जाग्रतपुरुषः एव मुख्यपुरुषः। जाग्रद्व्यक्तित्वं, जाग्रतपुरुषत्वं, जाग्रतरूपमेव मुख्यरूपं। जाग्रति यथा जीवोऽस्मि देहेन्द्रियादिसंयुक्तः, जाग्रतप्रपञ्चं सत्य, जाग्रतप्रपञ्चः सत्यः, अहमत्र वसामि जीवरूपेण अनुभवामि इति। आत्मानं जाग्रतप्रपञ्चमेव, जाग्रदवस्थामेव प्रधान अवस्थां, मुख्यावस्थां मन्यते। कञ्चित् कालं जाग्रदवस्थां विस्मरामि, न तु सर्वथा त्यक्त्वा गच्छामि इति न मन्यन्ते। मूलाविद्यावादिनां प्रक्रियायां स्वप्नावस्थां यदा गच्छति, जागरितावस्थायां सर्वथा न त्यजति। जाग्रदवस्थायाम् एव विद्यमानः विस्मरत्येव एवं मन्यन्ते ते। जाग्रदवस्थां विस्मरति, न तु सर्वथा त्यजति। जाग्रदवस्था पुरुषः एव, जाग्रदवस्थायां विद्यमानः जाग्रतप्रपञ्च एवं मन्यन्ते मूलाविद्यावादिनः। जाग्रतप्रपञ्चं विस्मरामि, जाग्रतपुरुषः प्रपञ्चं विस्मरामि इत्युक्ते देहमपि विस्मरामि, देहसमेतं प्रपञ्चं विस्मरामि, किन्तु मनः जीवभावः स एव। मनः अस्ति, स एव जीवः, स एव जीवः, स एव मनस्संयुक्तः, किन्तु तत्र मनः अपि द्विविधं भवति। जाग्रतमनसि स्वप्नमनः कल्पयति इति मन्यन्ते ते। जाग्रतमनसि जाग्रतप्रमातरि, एवं पश्य मूलाविद्यावादिनां प्रक्रिया। जाग्रतमनसि जाग्रतप्रमातरि स्वप्नप्रमातृत्वं कल्प्यते। जाग्रतप्रमातरि स्वप्नप्रमातृत्वं कल्प्यते, जाग्रतमनसि स्वप्नमनः कल्प्यते इति मूलाविद्यावादिनां प्रक्रिया। तर्हि जाग्रतमनसि एव स्वप्नमनः कल्प्यते, स्वप्नप्रपञ्चः कल्प्यते, तर्हि जाग्रत्स्मरणं भवेत्। जागरितप्रपञ्चस्य जागरितमनसः जागरितप्रमातुः स्मरणं भवेत्। ते मन्यन्ते स्मरणं न भवति, किन्तु तत्र आश्रयरूपेण तिष्ठत्येव। जाग्रतप्रमातृत्वम् आश्रयरूपेण तिष्ठति। तत्काले तत्र विषये निमग्नो भवति, तावदेव। स्वप्नप्रमातरि निमग्नो भवति। तदर्थम् उदाहरणं ददति, यथा लौकिकविषये पुस्तकं पठन् पुरुषः जागरित अवस्थायामेव पुस्तकं पठन् अथवा नाटकं पश्यन्, चलच्चित्रं वा पश्यन्, तत्र चलच्चित्रकथां पश्यन् तत्र तस्मिन्नेव किमुच्यते निमग्नः सन् आत्मानं विस्मृत्य पश्यति, किन्तु आत्मानं न विसृजति। जागरिते यदा चलच्चित्रं पश्यति अथवा कादम्बरी कथां पठति, कादम्बरीकथायाः पठनकाले जाग्रतप्रमातृत्वं न नश्यति, किन्तु आच्छन्नं भवति। जाग्रतप्रमाता आच्छन्नो भवति, तावदेव। जाग्रतप्रमाता आच्छन्नो भवति, जाग्रतमनः आच्छन्नं भवति, तावदेव मन्यन्ते। तस्मिन् मनसि स्वप्नप्रपञ्चः कल्प्यते। अत एव स्वप्नप्रपञ्चस्य आधारः जाग्रतमनः इति मन्यन्ते। स्वप्नप्रमातुः आधारः जाग्रतप्रमाता एव। जाग्रतप्रमाता स्वप्नप्रमातृत्वम् अध्यस्तम्। एतत्तु मूलविद्यावादिनां प्रक्रिया, मा विस्मर। एतत् मनसि कृत्वैव शृणु। जाग्रतप्रमाता अधिष्ठानं, स्वप्नप्रमाता अध्यस्तम्। स्वप्नमनः अध्यस्तं, जाग्रतमनः अधिष्ठानं। जाग्रतमनसि स्वप्नमनः कल्प्यते। जाग्रतप्रमातरि स्वप्नप्रमातृत्वं कल्प्यते। अत एव उच्यते प्रातिभासिकसत्यमिति। प्रातिभासिकसत्यं व्यावहारिकसत्ये एव अध्यस्यते।
यथा रज्जौ सर्पाध्यासो भवति, यद्यपि रज्ज्वध्यासः सर्पाध्यासः एतत् सर्वमपि मिलित्वा आत्मनि अध्यस्तं भवति। एवं किमुच्यते सत्तात्रैविध्यं, सत्तात्रैविध्यं त्रिविधसत्ता भवति, पारमार्थिकसत्ता, व्यावहारिकसत्ता, प्रातिभासिकसत्ता इति। पारमार्थिकसत्यं तु ब्रह्मैव आत्मैव, व्यावहारिकसत्यं तु प्रमातृत्वं जगच्च, जीवभावः जगच्च व्यावहारिकसत्यं। किन्तु जीवभावे जगति जगदन्तर्गतः जीवभावे अन्यः जीवः कल्प्यते, जाग्रत जीवे अन्यो जीवः कल्प्यते, तत् प्रातिभासिकसत्यम् इति मन्यन्ते। अत एव स्वप्नप्रपञ्चः प्रातिभासिकसत्यः, स्वप्न प्रपञ्चः जाग्रत मनसि सृज्यते। स्वप्न प्रपञ्चः जाग्रत मनसि विद्यते, स्वप्न मनः, तत्र त्रयो पदार्थाः सन्ति स्वप्ने। स्वप्न प्रमाता, वदामि किम्? स्वप्न प्रमाता, स्वप्न मनः, स्वप्न प्रपञ्चः। स्वप्न प्रमाता जाग्रत प्रमातारम् आश्रित्य प्रतिभासते। स्वप्न मनसि एव स्वप्न प्रपञ्चो भवति। स्वप्न प्रपञ्चः स्वप्न मनसा एव कल्पितः, स्वप्न मनसः सकाशात् स्वप्न प्रपञ्चः पृथक् न भवति। मूलविद्यावादिनां प्रक्रिया। अत्र एतत् सर्वं स्पष्टम् अवगम्यते, जाग्रद्दृष्ट्या कल्पितम् इति भाति। एवं किल? जाग्रद्दृष्ट्या कल्पिता, जाग्रद्दृष्ट्या रचिता प्रक्रिया। जाग्रदवस्थायां पश्य, अत्र जाग्रत प्रमाता अस्ति, जाग्रत मनः अस्ति। जाग्रत प्रमाता जाग्रत मनः जाग्रत प्रपञ्चे वर्तते। मूलविद्यावादिनां प्रक्रियायां जाग्रत प्रमाता जाग्रत मनसि वर्तते, जाग्रत प्रमाता जाग्रत मनः उभे अपि जाग्रत प्रपञ्चे वर्तते, उभयमपि। जाग्रत प्रमाता जाग्रत मनः उभयमपि जाग्रत प्रपञ्चे वर्तते, स्थूलप्रपञ्चे। स्थूलप्रपञ्चं नाम स्थूलदेह समेतं। स्थूलदेहस्तु जाग्रत प्रपञ्चे वर्तते। यदा स्वप्नं गच्छति तदा स्थूलदेहं परित्यज्य मनः मात्रं गृह्णाति। स्थूलदेहं स्थूलप्रपञ्चं, जागरित अवस्थागतं प्रपञ्चं स्थूलदेहञ्च उभयमपि परित्यज्य प्राणमपि, स्थूलदेहं प्राणञ्च, प्राणं स्थूलदेहं जाग्रत प्रपञ्चञ्च जाग्रदवस्थायामेव अवस्थाप्य स्वप्नं मात्रं गृहीत्वा प्रमाता स्वप्नं मात्रं गृहीत्वा मनः मात्रं गृहीत्वा स्वप्नं गच्छति। जाग्रत प्रमाता मनः मात्रं गृहीत्वा स्वप्नं गच्छति। तेन किं भवति? इन्द्रियाणि न भवन्ति। इन्द्रियाणि कदा भवन्ति? इन्द्रियैः पदार्थसंयोगे सति जाग्रदवस्थायां भवति। इन्द्रियैः पदार्थ, कुतः? इन्द्रियाणि देहे भवन्ति। इन्द्रियाणि देहेन संयुक्तान्येव भवन्ति। इन्द्रियाणि देहेन संयुक्तान्येव बाह्यप्रपञ्चं द्रष्टुं शक्नुवन्ति। अत एव यदा देहाभिमानं त्यजति इन्द्रियाभिमानमपि त्यजति। एते मूलविद्यावादिनो मन्यन्ते, यदा जागरितदेहं त्यजति जागरित इन्द्रियाणि अपि त्यजति। तर्हि स्वप्ने किं गच्छति जाग्रदवस्थातः? అంటే कियन्तम् अंशं नेष्यति तत्र? जाग्रत प्रमातारं जाग्रत मनः,
एतावन्नेष्यति जाग्रत मनोमात्रं नेष्यति अत एव मनसा संयुक्तः तत्र तिष्ठति जागरित देहं जागरित इन्द्रियाणि जागरित प्राणः जागरित प्रपञ्चः एतत् सर्वं जागरित अवस्थायामेव त्यक्त्वा जागरित अवस्थायामेव किञ्चित् किमुच्यते जागरित अवस्थायामेव स्थित्वा जागरित अवस्थां विस्मरति न तु सर्वथा त्यजति जागरित अवस्थां न त्यजति जागरित अवस्थां विस्मरति तावदेव अतएव जागरित अवस्थायाम् एव एकस्मिन् कोणे स्थित्वा एकस्मिन् पार्श्वे अंशमात्रे जागरित अवस्थायाम् एव अंशमात्रे स्थित्वा स्वप्नं कल्पयति मूलाविद्यावादिनां प्रक्रिया अस्माभिः सुखेन अवगन्तुं शक्यते यदि जाग्रद्दृष्ट्या लौकिक सामान्य मनुष्यदृष्ट्या पश्यामः तत्र सार्वत्रिक अनुभवदृष्ट्या न पश्यन्ति सार्वत्रिक अनुभवदृष्ट्या पश्यामश्चेत् त्रयाणाम् अवस्थानां समानदृष्टिर्भवति एतत्तु अनन्तरं वक्ष्यामि अधुनैव वक्तव्यं किं जाग्रदवस्था स्वप्नावस्था सुषुप्त्यवस्था तिसॄणाम् अवस्थानां समानदर्शनं यस्मात् भवति तत् साक्षिदृष्टि पूर्णानुभवदृष्टि तद्दृष्ट्या पश्यति हृदय निहितं गुहायाम् इत्युक्ते सा हृदयगुहा स पूर्णानुभवदृष्ट्या तिसॄणाम् अवस्थानां दर्शनं समानतया यस्यानुभवदृष्ट्या द्रष्टुं शक्यते तम् अनुभवं गृहीत्वा सच्चिदानन्दस्वामिनां प्रक्रिया प्रवर्तते किन्तु मूलाविद्यावादिनां प्रक्रिया जाग्रत प्रमातारमाश्रित्य प्रवर्तते जाग्रत प्रमाता एव आधारभूतः मूलः जाग्रत प्रमाता जाग्रत अवस्थातः किं किं विसृजति जाग्रत प्रपंचं विसृजति जाग्रत देशकालं विसृजति जागरित देहं विसृजति इन्द्रियाणि विसृजति प्राणं च अत्रैव अवस्थाप्य जागरित अवस्थायाम् एव एकस्मिन् अंशमात्रे मनः प्रमातारम् एतद्वयमेव रक्षति मनः प्रमाता अस्ति किन्तु तदा न स्मरति कुतः इति चेत् प्रमाता तत्र प्रपञ्चे निमग्नत्वात् स्वप्नप्रपञ्चानुभवेन तादात्म्यं प्राप्नोति इति स्वप्नप्रमातारं तदा न स्मरति यद्यपि विद्यते जागरित प्रमाता विद्यते किन्तु न स्मरति कुतः जागरित प्रमातरि प्रमातारम् आच्छादयति स्वप्नप्रमाता जागरित प्रमातारम् आच्छादयति स्वप्नप्रमाता यथा रज्जुं सर्पः आच्छादयति जागरित प्रमातारं स्वप्नप्रमाता आच्छादयति स्वप्नमनः जागरित मनः आच्छादयति अतएव तस्मिन् मनसः एकस्मिन् अंशे एव वसति जागरित मनसः जागरित स्मरणं कुतो न भवति स्वप्ने यदि मनः स एव मनः तदेव मनः जागरित मनसि एव स्वप्नं कल्प्यते स्वप्नं जायते तर्हि जागरित स्मरणं कुतो न भवति जागरित मनसः अंशमात्रे वसति अन्यत् मुख्यांशं त्यजति विस्मरति स्वप्नस्य मुख्यांशं विस्मृत्य अंशमात्रं गृहीत्वा तस्मिन् अंशे एव स्वप्नं कल्पयति अत्यल्प अल्पांशे जागरितस्य अथवा आधुनिक सैकालजी भाषायाम् उक्ते सति कान्शियस् माइंड त्यजति सबकान्शियस् माइंड नेष्यति कान्शियस् माइंड त्यजति कान्शियस् माइंड जागृत अवस्थायां भवति सबकान्शियस् अनकान्शियस् माइंड नेष्यति सबकान्शियस् माइंड इत्युक्ते मनसः जागरित अवस्थायां ये अनुभवाः जाताः अनुभवानां स्मरणम् एतद्वयं न भवति जागरित अनुभवानां स्मरणं न भवति किन्तु संस्कारान् मात्रं नेष्यति
केवलं संस्कारान् नेष्यति। अनेन किं भवति? मनसः अंशः तिष्ठति, अंशः आच्छाद्यते। ಅಂದರೆ येन मनसः भागद्वयं भवति। ये जागरितभागः स्वप्नभागः। जागरितभागस्तु मनसः प्रधानभागः, स्वप्नभागस्तु आंशिक एव। सो प्रधानभागे न वसति। स प्रधानभागस्तु प्रधानभागस्तु जागरिते भवति। अतएव यदा प्रधानभागेन तादात्म्यं त्यजति, अतएव जागरितावस्था विस्मृता भवति। जागरितावस्था विस्मृता भवति कुत इति चेत् तत्र सुषुप्त्या निद्रया आच्छन्नो भवति। निद्रया आच्छन्नो भवति इति जागरितावस्थायाः प्रधानभागं विस्मरति, अल्पभागे अत्यल्पभागं गृहीत्वा अत्यल्पभागेन तत्र मनः कल्पयति, स्वप्नप्रमातारं कल्पयति, स्वप्नप्रपञ्चं च कल्पयति। पश्य, स्वप्नप्रमातारं स्वप्नमनः स्वप्नजगत् स्वप्नदेशकालौ एतत् सर्वं तस्मिन् मनसि कल्पयित्वा अनुभवति, तदेव प्रातिभासिकसत्यमुच्यते। कल्पयित्वा यदा जागर्ति तदेव स्वप्नप्रमाता आत्मानं स्वप्नप्रमातारमुत्सृज्य प्रमातृरूपेण अवतरति। नावतरति, जागर्ति इति वक्तव्यं। नावतरति, जागर्ति, स्वप्नप्रमातृरूपेण अवतरति। सी जाग्रत प्रमाता स्वप्नप्रमातृरूपेण अवतरति। तदवतारम् उत्सृज्य तत् स्वप्नप्रमातृरूपम् अवतारं विसृज्य स्वरूपं प्राप्नोति। स्वकीयरूपं तु जाग्रतप्रमातृरूपं। तदा किं भवति? मनसः अन्यप्रधानभागं गृह्णाति। मनसः प्रधानभागं यदा यदा किमुच्यते तादात्म्यं करोति, प्रधानभागं यदा गृह्णाति तदा इन्द्रियाणि आयान्ति, प्राणस्य अभिमानम् आयाति, देहेन अभिमानम् आयाति, तदा जागृतप्रपञ्चं द्रष्टुम् आरभते। एतत्तु लौकिकदृष्ट्या स्पष्टमिव भाति। अतएव यदा अस्मत् सच्चिदानन्देन्द्रस्वामिनाम् अनुयायिनः अनुभवानुसारी प्रक्रिया इति उक्ते सति ते अपि वदन्ति अस्माकमपि अनुभवानुसारी इति वदन्ति। अनुभवानुसारी इति पदं सर्वैः प्रयुज्यते। अनुभवानुसारी इति सर्वैः प्रयुज्यते। तैरप्युच्यते अनुभवानुसारम् किन्तु तेषां जाग्रदनुभवानुसारम् इति विशेषः द्रष्टव्यः। ते अपि मन्यन्ते अनुभवानुसारं सच्चिदानन्दस्वामिभिरेव कल्पितं, वृथा कल्पितं, किन्तु अस्माकमेव अनुभवानुसारी इति ते वदन्ति। किन्तु यदा ते वदन्ति अनुभवानुसारी, तत् कस्य अनुभवानुसारी इत्युक्ते जाग्रदनुभवानुसारी। अस्माकं तु पूर्णानुभवानुसारी, सार्वत्रिक अनुभवं पूर्णानुभवानुसारी। यत्र जाग्रत् स्वप्न सुषुप्तयः तिस्रो अपि अवस्थाः समानतया दृश्यन्ते, समानदूरेण दृश्यन्ते। जाग्रदवस्था पक्षपातो नास्ति तत्र। जाग्रत् प्रमाता स्वप्नं न पश्यति, जाग्रत् प्रमाता सुषुप्तिं न पश्यति। अस्मत् प्रक्रियायां, तेषां प्रक्रियायां जाग्रत् प्रमाता एव स्वप्नं पश्यति, जाग्रत् प्रमाता एव सुषुप्तिं पश्यति। जाग्रत् प्रमाता प्रधानः, जाग्रत् मूलाविद्या निरासः अवगम्यते यदा अयं भेदः स्पष्टम् अवगम्यते। तेषां प्रक्रिया अयमस्ति, तेषां प्रक्रिया इयम्। एतत् गृहीत्वा अत्र मूलाविद्या निरासा सर्वापि इममेव अंशं भेदम् इममेव भेदं मनसि कृत्वा प्रवर्तते सर्वोपि मूलाविद्या निरासग्रन्थः। प्रधानः जागरित अवस्था दृष्ट्या स्वप्नं पश्यन्ति, सुषुप्ति पश्यन्ति। तेन किं भवति? अवस्थात्रय विवेकेन जाग्रत प्रमातृत्वं न नश्यति। कुतः? जाग्रत प्रमाता इव तिसॄणाम् अवस्थानां मूलपुरुषो भवति।
तिसॄणाम् अवस्थानां मूलपुरुषः जाग्रत् प्रमाता भवति तेषां प्रक्रियायाम्। अस्मत् प्रक्रियायां यदा अवस्थाः एव अनुभवदृष्ट्या दृश्यन्ते यत्र जाग्रत् प्रमात्रानुभवोऽपि त्यज्यते। जाग्रत् प्रमात्रानुभवः जाग्रदवस्थायाम् एव वर्तते, यदा स्वप्नः जाग्रत् प्रमात्र न पश्यते, न दृश्यते, जाग्रत् प्रमाता न पश्यति। इतोपि पूर्णं वदामि, तत् मूलाविद्याप्रक्रियां पश्य। जागरित प्रमाता स्वप्नं दृष्ट्वा यदा पुनः आयाति, स्वस्थानं प्राप्नोति, स्वस्थानं जागरित अवस्थां प्राप्नोति, तदा किं भवति? स्वप्न प्रमातृत्वं त्यजति, स्वप्नमनः त्यजति। स्वप्नमनः इत्युक्ते संस्कारैः कल्पित स्वप्नप्रपञ्चः। तत्र स्वमनसि कल्पितः स्वप्नप्रमातृत्वं, स्वमनसि कल्पितः स्वप्नप्रपञ्चः स्वप्ने पश्यति। तत्काले स्वप्नप्रपञ्चः जागृत प्रपञ्चं जागरित प्रमातारं जागरित मनः आच्छादयति। जागरित मनः जागरित प्रमातारम् आच्छादयति इति स्वप्नप्रपञ्चं दृष्ट्वा पुनः यदा जागर्ति किं भवति? स्वप्नमनः स्वप्नप्रमातारम् एतद्वयम् उत्सृज्य जागरितम् आयाति। अत एव जागरित प्रमाता स्वप्नप्रमातारं स्मरति, स्वप्नावस्थां स्मरति। यदि जागरित प्रमाता तत्र नासीत्, कथं स्वप्नावस्थां स्मरति जागरित प्रमाता? अत एव स्वप्नावस्था अध्यस्ता। स्वप्न प्रमाता, स्वप्न मनः, स्वप्न प्रपंचः एतत्त्रयं मिलित्वा स्वप्न प्रपंचः। स्वप्न प्रपंचः स्वप्न प्रपंचः यद्यपि अध्यस्तः, किन्तु तत्र स्वप्न प्रमाता इव मिथ्या, तत्र जाग्रत प्रमाता सत्यं। वेकर इज रियल इति मन्यन्ते। जागरित प्रमाता सत्यः, स एव स्वप्न प्रमातुः अधिष्ठानं भवति। अत एव जागरितमागत्य इत्युक्ते स्वप्न प्रमातारं विसृज्य जागरित प्रमातृत्वं पुनः धारयति। तदा जागरित प्रमाता स्वप्नं सर्वं स्मरति। स्वप्नकालः जागरित मनसि वर्तते, स्वप्नदेशः जागरित मनसि वर्तते, स्वप्नप्रपञ्चः जागरित मनसि कल्प्यते, स्वप्नप्रमाता जागरित प्रमातरि कल्प्यते। जागरित प्रमातरि स्वप्न प्रमाता एवं। यदा सुषुप्तिं गच्छति स एव जागृत प्रमाता। यदा सुषुप्तिं गच्छति स्वप्न प्रपंचस्तु प्रातिभासिक प्रपंचत्वात् अपनीत एव। स्वप्न प्रपंचः स्वप्न प्रमाता स्वप्न मनस्तु अपनीत एव, किन्तु जागरित प्रपंचः तिष्ठति। जागरित प्रमाता जागरित मनः एतत् सर्वं तु परित्यज्य सुषुप्तिं गच्छति। सुषुप्तौ किं भवति? जीवभावः भवति, किन्तु जीवभावः सुप्तो भवति, अव्यक्तो भवति। तत्र अविद्यावृत्तौ अविद्याप्रत्यये अविद्यावृत्तौ लयमेष्यति। तत्र लीनः भवति। लयो नाम प्रत्ययः। सुषुप्तौ वृत्तिरस्ति, तत् मूलाविद्यावृत्तिः मायावृत्तिः अथवा अविद्यावृत्तिरस्ति। तत् अविद्यावृत्त्यौ लयमेष्यति। लयो नाम वृत्तौ लयः। अवगतः? जाग्रत प्रमाता मनः प्रपंचः एतत् त्रयं वर्तते, किन्तु त्रयाणां भेदः नावगम्यते। भेदं विस्मृत्य त्रयाणाम् एकीकरणं भवति तावदेव। सर्वम् एकी भवति, सर्वं मिश्रितमिव भवति। पिण्ड इव मृदी
ಮೃತ್ತಿಕಾಯಾಂ ಮೃತ್ತಿಕಾಪಿಂಡ ಇವ ಸರ್ವಾಣಿ ರೂಪಾಣಿ ತತ್ರ ಮಿಲಿತಾನಿ ಭವಂತಿ ಸಮ್ಮಿಲಿತಾನಿ ಭವಂತಿ ಭೇದಃ ಅವಗಂತುಂ ನ ಶಕ್ಯತೆ ತತ್ ಅವ್ಯಕ್ತರೂಪಃ ಅವ್ಯಕ್ತೋ ವಾ ಮಾಯಾ ಮೂಲಾವಿದ್ಯಾ ತೇಷಾಂ ಪ್ರಕ್ರಿಯಾಯಾಂ ಏತತ್ರಯಂ ಏಕಮೇವ ಮೂಲಾವಿದ್ಯಾ ಪ್ರತ್ಯಯಃ ಅವ್ಯಕ್ತಃ ಅವಿದ್ಯಾ ಪ್ರತ್ಯಯಃ ಮಾಯಾ ಚ ತತ್ ಮಾಯಾ ಪ್ರತ್ಯಯೇ ಸ್ವಪಿತಿ ಸಾ ಚ ಸ್ವಪ್ರಾವಸ್ಥ ಸಮಯೋ ಜಾತಃ ಅಲ್ಲವೇ. ಮಿಕ್ಕದು ಅನಂತರಂ ವಕ್ಷ್ಯಾಮಿ ಅಲ್ಲವೇ, ನಾಳೆ ಹೇಳ್ತೀನಿ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ ತತ್ಸತ್.